हयग्रीवात् परमस्ति पावनं न हयग्रीवात् परमस्ति देवतां न हयग्रीवं प्रणिपात्य सीदसि तेजसा परेण केन तेलमानमन्तो परिङ्गिद पर्वतेन कल्लकानकुन्तो परिङ्गिद सूर्यन्तेन केन ऐं बीजः ये जम्प्रेणो नारायणस्य ब्रूदकानमालो न हयग्रीवात् परमस्ति मङ्गलं न हयग्रीवात् परमस्ति पावनं न हयग्रीवात् परमस्ति देवतां न हयग्रीवं प्रणिपात्य सीदसि दीक्षा मध्यत्रे दिकेन मेन दीक्षा परक्यत्रे परिहान्य पर्यमेन चेला पर्यन्ते जिन वर्यगानमानमूले पर्यन्देवो नारायणस्य बोधकानमूले न हयग्रीवात् परमस्ति मङ्गलं न हयग्रीवात् परमस्ति पावनं न हयग्रीवात् परमस्ति देवतां न हयग्रीवं प्रणिपात्य सीदसि कर्रवानमे नमः कर्रवानदुन्दो तरङ्गवानमे नमः तरङ्गवारदुन्दो पर्यत्राणिदे परिङ्गिदे पर्यत्राणिम्ब परिम्बितो हि नारायणस्य प्राणवारमूले न हयग्रीवात् परमस्ति मङ्गलं न हयग्रीवात् परमस्ति पावनं न हयग्रीवात् परमस्ति देवतां न हयग्रीवं प्रणिपात्य सीदसि ऐदरा कन्यत्रेतमे मेनहे ऐदरा हैदत्रा विदङ्गते हयमेस्तगे मल्लतेन हैदरा परिङ्गिद पर्यत्रे पर्यमान देवरे प्रपञ्चानेः नारायणस्य प्रभूतकाने न हयग्रीवात् परमस्ति मङ्गलं न हयग्रीवात् परमस्ति पावनं न हयग्रीवात् परमस्ति देवतां न हयग्रीवं प्रणिपात्य सीदसि पर्यमा पर्यन्द्रे दिन पर्यमान धर्म पर्यङ्गमा धर्ममा तुल्यङ्गे दिन धर्ममन्न कन्ना कुल्यमा कुल्यते धर्यमा धर्मो दिन धर्मादिक धर्म अरिञ्जतेनो नारायणस्य धर्मोदि धर्म न हयग्रीवात् परमस्ति मङ्गलं न हयग्रीवात् परमस्ति पावनं न हयग्रीवात् परमस्ति देवतां न हयग्रीवं प्रणिपात्य सीदसि देवस्यो पदिङ्गिता देवरान देवरस्यो देवरहस्यो परिङ्गिता पर्यत्राण येन कानरहस्यो देवस्यां प्रदन्ने देवरहस्य विद्यन्त्रे दिनः पर्यन्ते दिने रहस्यो नारायणो परमरहस्यो न हयग्रीवात् परमस्ति मङ्गलं न हयग्रीवात् परमस्ति पावनं न हयग्रीवात् परमस्ति देवतां न हयग्रीवं प्रणिपात्य सीदसि धेरता धैर्यत्रेति मे पुंयत्रे दिन धेरता पर्यत्रा वदिङ्गते वर्यन्त्रे दिन ऐं बीजः पिरिङ्गत्रे हसौं यद्गन्ते दिन हसौं दूरन्ते नोके नारायणस्य हसौं कच न हयग्रीवात् परमस्ति मङ्गलं न हयग्रीवात् परमस्ति पावनं न हयग्रीवात् परमस्ति देवतां न हयग्रीवं प्रणिपात्य सीदसि न हयग्रीवं प्रणिपात्य सीदसि न हयग्रीवं प्रणिपात्य सीदसि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवोपास्महे गीतप्रणो गीतसर्ववागीश्वरेश्वर सर्ववेदमया चिन्त्या सर्वं बोधय बोधय ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो असौ प्रचोदयात्।